श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीमान्वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि नमः पन्नगनद्धाय वैकुण्ठवसवर्तिने मन्दराय गरुत्मते गरुडमखिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्ठवैकुण्ठपीठीकृतस्कन्धमीडे स्वनीडागतिप्रीतरुद्रासुकीर्तिस्तना गाढोपगूढस्फुरत्कण्टकौव्रात वेधव्यधावेपमानद्विजिवाधिपाकल्प विस्फार्यमाणस्फटा वाटिका रत्नरोचिश्छटा कान्तिकल्लोलिनीराजितम् जयगरुडसुपन्न दर्वीकराहार देवाधिपाहारहारिन् दिवौकस्पतिक्षिप्तदम्भोलिधाराकिणाकल्प कल्पान्तवातूलकल्पोदयानल्प मत्कारदैत्यारि ीरायितोऽद्यचमत्कारदैत्यारिजैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन् मरुत्पञ्चकाधीश सत्यादिमूर्ते न कश्चित्समस्ते नमस्ते पुनस्ते नमः नम इदमजहत्सपर्याय पर्याय निर्यातपक्षानिलास्फालनोद्वेलपाधोऽधि वीची च पेटाहतागाधपातालभाङ्कारसङ्क्रुद्धनागेन्द्रपीडाश्रुणीभाव भास्वन्नखश्रेणये चण्डतुण्डाय नृत्यद्भुजङ्गभ्रुवे वज्रिणे दंष्ट्रया तुभ्यमध्यात्मविद्या विधेया विधेया भवद्दास्यमापादयेधा दयेधास्य मे मनुरनुगतपक्षिवक्त्रस्फुरतारकस्तावकश्चित् भानु प्रिया शेखरस्त्रायताम् न स्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन् वलद्वेषिदर्पज्वलद्वालखिल्य प्रतिज्ञावती स्थिराम् तत्त्वबुद्धिं परां भक्तिधेनुम् जगन्मूलकन्दे मुकुन्दे महानन्ददोग्ध्रीं दधीधा मुधा का महीना महीना महीनान्तकष्त्रिंशद्गणचरणो नरपरिपाटीनवीनगुम्भगणः विष्णुरथदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहं विचित्रसिद्धिदः सोऽयं वेङ्कटेशविपश्चिता गरुड्वजतोषाय गीतो गरुडदण्डकः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः वासुदेव